श्रीगुरुभ्यो नमः। श्रीमद्धनुमद्भीममध्वान्तर्गतरामकृष्णवेदव्यासात्मकलक्ष्मीहयग्रीवाय नमः। अथ श्रीमदानन्दतीर्थभगवत्पादाचार्यविरचिते श्रीमन्महाभारततात्पर्यनिर्णये पाण्डवस्वर्गारोहणं नाम द्वात्रिंशोऽध्यायः। ततः कुरुक्षेत्रमवाप्य कृष्णो दीक्षां प्रपेदे द्विषडब्दसत्रे। स एव च व्यासभृगुद्वहात्मा चक्रेऽत्रसादस्य मजो प्रमेयः। तत्र त्विजो दक्षभृगुप्रधानाः पार्था यदूनां प्रवरैः समेताः। ब्रह्मेश शक्रप्रमुखास्तुराश्च चक्रुः सुसाचिव्यमनन्तदासाः। सर्वे च जीवा वसुधातलस्था येन्येऽन्तरिक्षद्युमुखोत्तरेषु। वसन्ति नारायणपादसंश्रयास्ते चात्र सर्वे मुमुदुः सनागाः। सुनिर्णयस्तत्त्वविनिर्णयार्थिनां तत्त्वस्य च भूदिहवादशीलिनां। मिथो विवादात् सुरभूसुराणां वाक्याद्धरेर्व्यासभृगुद्वहात्मनः। धर्मार्थकामानखिलानवापुस्तदर्थिनो मुक्तिमपीह कृष्णात्। यथेष्टपानाशनवाससो जना विचेरुरत्रामरमानवादयः। क्षेत्रं तदासीद्धरिलोकसम्मितं यदीयुरत्राखिलसज्जनायुतिम्। नानाप्तकामाश्च यतो बभूवुर्निर्यत्नदृश्यश्च यतोऽत्र केशवः। द्वादशाब्दं महासत्रमेवमेतादृशं हरिः समाप्यावभृतस्नातः पूजयित्वाखिलाञ्जनान्। स्वकुलं सञ्जिहीर्षुः स विप्रशापमजीजनत्। उपदिश्य परं ज्ञानमुद्धवायामुनाश्रमम्। बदर्याख्यं प्रापयित्वा सप्तमाब्दं शतोत्तरम्। प्रतीक्षन् पालयामास पार्थैः सह भुवं प्रभुः। समारब्धं कलियुगं यदा दुर्योधनोपतत्। षट्त्रिंशाब्दं पुनः कृष्णः कृतमेवान्ववर्तयत्। कृतादपि विशेषोऽयं यत्पुण्यस्याधिकं फलम्। अल्पमेव च पापस्य कालात् कृष्णाज्ञया तथा। एवं सुधार्मिके लोके हरिभक्तिपरायणे। नष्टेषु कलिलिङ्गेषु युगवृत्तिमभीप्सवः। ब्रह्मरुद्रादयो देवास्तुत्वा केशवमव्ययम्। व्यज्ञापयन् स्वलोकाप्तिमोमित्याह स चाच्युतः। प्राचुर्ये सज्जनस्य स्यान्न कलेर्वृद्धिरञ्जसा। इति स्वकुलसंहृत्यै प्रभासमनयत् प्रभुः। पुण्यक्षेत्रेऽपि न मृतिः स्वगृहे त्वतिधर्मदा। गत्वैवाल्पमपि क्षेत्रं स्यान्महत्फलमित्यजः। प्रकाशयितुमेवैतान् प्रभासाय कुशस्थलात्। नीत्वा दानानि सद्धर्मांस्तैरकारयदच्युतः। ते ततः शापदोषेण कृष्णेनैव विमोहिताः। मैरेयमत्ता अन्योन्यन्निपात्य स्वान्तनुङ्गताः। तद्दृष्ट्वा बलदेवोऽपि योगेन स्वतनुञ्जहौ। ततः परेशो गणितानुभावः स्वसारथिं पाण्डवानां सकाशम्। स्वलोकयानप्रतिबोधनाय स्वस्यानुचैषान् त्वरयाभ्ययातयत्। अथासतः पिप्पलमूल ईशितुरूरुस्थितं पादतलं सुताम्रम्। दृष्ट्वा जरानाम ससर्जशल्यं भक्तोऽप्यलं रोहितं शङ्कमानः। अच्छेद्याभेद्यदेहस्य शल्ये पादमुपस्थिते। समीपमागतो व्याधो दृष्ट्वा भीतोपतद्भुवि। विप्रवाक्यं मानयानः कारयित्वा मुना हरिः। पापं मां जहि देवेति याचन्तमनयद्दिवम्। पादप्रहारदोषेण तं भृगुं व्याधताङ्गतम्। पश्चात्तापेन भक्त्या च सुप्रीतस्तच्छरीरिणम्। स्वाज्ञाप्राप्तविमानेन दिवन्निन्ये जनार्दनः। नीचायोनिर्नीचनीचकर्माप्तन्नीचकर्मतः। अदुष्टत्वात्तु मनसो भक्तिलोपो न चाप्यभूत्।
भृगोरत्रा बुद्धिपूर्वन्नातिदोषकृदप्यभूत्। ततो विरिञ्चेश पुरन्दराद्याः पुनस्तुवन्तोऽभिययुः प्रणम्य। कृष्णं स चाश्वे वययौ स्वलोकं स्वतेजसा सर्वमिदं प्रकाशयन्। गोपालमन्त्रं भजतां फलप्रदस्त्वेकेन रूपेण स भुव्यदृश्यः। तस्थौ द्वितीयेन च सूर्यमण्डले तृतीयमासीच्छिवपूजितं वपुः। सम्पूजितं ब्रह्मलोके चतुर्थं कञ्जोद्भवेनाथ परं स्वधाम। समाप्नुवानं वपुरस्य पञ्चमं भक्त्यान्वयुर्देववराः स्वशक्त्या। तत्तेजसा ते प्रविमुष्टदृष्टयः पुरुष्टुताद्या अमितोरुदीधितेः। यावत् स्वगम्यं त्वनुगम्य तस्थुर्निमीलिताक्षा विहतोर्ध्वचाराः। वीन्द्रेशेषानुगतः स्वयं भूर्धामप्रविष्टं तमजं प्रणम्य। वीन्द्रादिकैरप्ययुतः स्वपित्रा श्लिष्टो रहश्चाकथयत्तथास्तौत्। सपूर्वरूपेण समेत्य चैक्यं विभज्य चेच्छानुसृतोऽथ रेमे। हरिश्रिया ब्रह्ममुखैश्च मुक्तैः सम्पूज्यमानोऽमितसद्गुणात्मा। ब्रह्मापि शर्वादियुतः स्वलोकं प्राप्तः पुनस्तत्र गतं च कृष्णम्। रेमेऽभिपश्यन् प्रतिपूजयंस्तं सुराश्च सर्वे रविबिम्बसंस्थम्। यतो न दर्शिता भ्रान्तिः प्रादुर्भावेष्वपि क्वचित्। देहत्यागानुसारेण हरिणा तदिहाच्युतः। मोहयित्वा सुरानन्दं तमः प्रापयितुं प्रभुः। चिदानन्दैकदेहोऽपि त्यक्तं देहमिवापरम्। दारुकोक्त्या समायातः पार्थस्तमदहत्तदा। रौहिणेयादिकानां च शरीराणि प्रधानतः। दारुको विष्णुलोकं तु पुनरापयथागतम्। तथैव जनमोहाय प्राप्यवह्नावदृश्यताम्। रुक्मिण्यगाद्धरेः पार्श्वं सत्या कृत्वा तपस्तथा। चिदानन्दैकदेहेऽपि द्विरूपे इव ते यतः। एकैवातः कृष्णवत्ते दुष्टान् मोहयतस्तथा। अन्या महामहिष्यस्तु त्यक्त्वा देहं हुताशने। काश्चित्तु तपसा त्यक्तदेहा हरिं ययुः। रौहिणेयादिकानां च भार्यावह्निमुखे तनुं। त्यक्त्वा स्वभर्तॄनेवापुः सर्वा एव पतिव्रताः। वसुदेवः पार्थमुखाच्छ्रुत्वैतद्योगमास्थितः। त्यक्त्वा देहं कश्यपत्वं प्राप कृष्णानुरागतः। तस्यार्जुनोऽश्वमेधाग्नावन्त्यकर्माकरोत्तदा। त्यक्तदेहास्तस्य भार्यावह्नौ प्रापुस्तमेव च। स्त्रियो बालांस्तथा दाय धनञ्चैव धनञ्जयः। विनिर्ययौ द्वारवत्यास्तान् जग्रास च सागरः। स्त्रीबालसहिते पार्थ एकस्मिन् पथि गच्छति। शापात् सुपापा आभीरास्त्रीजनान् जह्रुरुद्धताः। यास्ता षोडशसाहस्रवनिताः शतसंयुताः। कृष्णशापान्म्लेच्छवशं ययुर्दर्पनिमित्ततः। ह्रियमाणे धने चैव वनितासु च वासविः। युयुत्सुर्गाण्डिवं सज्जं कृच्छ्रेणैव चकारः। निघ्नं शत्रून् गाण्डिवेन शेषं रक्षन् कुरूनगात्। तदा कुरुक्षेत्रगतं जगद्गुरुं सुपूर्णविज्ञानबलाब्धिसत्सुखम्। तमेव वासिष्ठकुलोद्वहं हरिन्निरीक्ष्य दुःखेन पपातपादयोः। स तेन पुंसां प्रवरेण हेतुभिः सम्बोधितो ज्ञानतमोऽंशुमालिना। संस्थाप्य चेतः पुनरेव तस्मिन् जहौ शुचः प्रायश एव धैर्यात्। स्त्रियोम्लेच्छहृताः कृष्णप्रेषिताद्दाल्भ्यतः पुनः। गोविन्दैकादशीं श्रुत्वा कृत्वा सारस्वते जले। अर्जुनस्तु कुरुक्षेत्रे हार्दिक्ययुयुधानयोः। सुतौ सारस्वते चैव देशे राज्येऽभ्यषेचयत्। अनिरुद्धसुतं वज्रं प्रियं कृष्णस्य सद्गुणम्।
स शूरसेनेन्द्रप्रस्थराजानमकरोद्वशी स्त्रीबालांश्च धनञ्चैव तस्मिन् संस्थाप्य फल्गुनः ययौ भ्रातॄनशेषञ्च वृत्तं तेषामवर्णयत् ते वै वियोगसमयं स्मरन्तो मुरवैरिणः अभ्यषिञ्चन् भागवतं महाराज्ये परीक्षितम् स्त्रीहारिणाञ्च म्लेच्छानां वधायैनमयोजयत् कृतं च तेन तत् कर्म वोढ्रापैतामहीन्धुरम् समयं परिरक्षद्भिर्न पार्थैरेव तत्कृतं वासुदेवपदास्पृष्टभूकण्टकसमुद्धृतिः समयः पाण्डवानां हितस्यैवानुगतिः परम् अनुव्रजद्भिर्विश्वेशन्नास्माभिर्भूस्तदुत्सिता भोक्ष्या रक्ष्यापि वा तेषामित्येव समयः पुरा तत्र काली भीमभार्या वैष्णवं योगमास्थिता कृष्णयैकत्वमापन्ना त्यक्त्वा देहन्तु मानुषम् सुभद्राद्यास्तु या भार्याः पार्थानां तु तदाज्ञया युयुत्सुश्चात्र शिक्षार्थं पौत्रस्यैवावसन्पुरे सन्त्यज्य राजचिह्नानि वैष्णवं योगमास्थिताः वीराध्वानं ययुः सर्वे कृष्णया सह पाण्डवाः नात्यजल्लोभतस्तन्तु समुद्रमुपपावकः दृष्ट्वा ययाचे राजानन्तदुक्तः प्रास्यदं बुधौ प्रातिभाव्यन्तु वरुणे निस्तीर्याग्निरदृश्यताम् ययौ तेऽपि ययुः क्षिप्रं प्लवन्तः सप्तवारिधीन् अहोभिः सप्तभिर्योगं समारूढाः प्रदक्षिणम् कृत्वा क्वचिदसज्जन्त आसे दुर्गन्धमादनम् तत्र नारायणक्षेत्रे तेषां तन्वोपतन्क्रमात् द्रौपदी सह देवादिपञ्चानां तत्र मारुतिः स देहनाकानिच्छुत्वा देहप्रपतनं हि तत् तेषामिहेति याथार्थ्यं जानन् पप्रच्छ धर्मजम् केन केनापतद्देहो दोषेण न इति क्रमात् मृतिकाले हि यो यस्य दोषं वक्तृणमोचनम् तस्मात् स्यादुक्तदोषस्येत्याह यच्छ्रुतिरेव तत् ऋणमोक्षाय सर्वेषां भीमो दोषानवादयत् सोऽपीच्छापतितान् देहान् जानन् क्षुद्धकर्मणाम् अपश्यन् कारणं प्राह दोषात् स्यादेवमित्यपि राजा संभावनामात्रं न हि कार्यमकारणम् स्वच्छन्दमृत्यवो योगाद्देहानुत्सृज्य पाण्डवाः कृष्णाचापुः परं स्थानं यन्न यान्त्यपि देवताः इति श्रुतेर्न ते पापाद्देहांस्तत्यजुरूर्जिताः ऋणान्युन्मुच्य दोषोक्त्या स्वानां भीमस्वकान्तनुम् तत्याज परमं ध्यायन्नापचस्थानमुत्तमम् इति स्कन्दपुराणोक्तं व्यासवाक्यमृषीन् प्रति भीमादृते हि चतुर्षु पक्षपातस्तु वासवौ योग्य एवेति कृष्णाया न दोषः स्यात् कथञ्चन नीतिरूपे वीर्यबले महान्त्येषां यतः क्रमात् प्राणत्वाद्भोगशक्तिश्च न हि दोषाय मारुतेः यथा स्वरूपविज्ञानमात्मन्यपि न दोषकृत् इति व्यासस्मृतेरेषा मुक्तदोषोद्भवः कथम् कदाचिदतिमानोऽपि त्रयाणामेषु जायते तथापि तत्फलं नैतत्तारतम्यं हि मुक्तिगम् गुणदोषाधिकाल्पत्वादत्रस्थमपि हि श्रुतम् प्रारब्धकर्मनाशे हि पतेद्देहोऽप्यपापिनः युधिष्ठिरोऽपि हि स्वर्गं बुभुजेनैव तत्तनुः अतिमानादयो दोषाः कुत एव हि मारुतेः अनादिकालतः सर्वदोषहीना गुणाधिकाः सर्वजीवगणेभ्यो ये ते हि वायुत्वमाप्नुयुः ऋजवो नाम ये देवा देवानामपि देवताः
अभावं ह्यतिमानादेर्भीमस्याह च केशवः यत्किञ्चात्मनि कल्याणं सम्भावयसि पाण्डव सहस्रगुणमप्येतत् त्वयि सम्भावयाम्यहम् इति तस्माद्यथा युद्धे धर्महानिममन्यत एवमत्राप्यधर्मेण देहपातं नृपो ब्रवीत् पूज्येभ्यः पूर्वमेवैषान् देहपातमभीप्सताम् तत्कामाद्देहपातो भून्नपापान्मुच्यतां यथा न हि पापफलान्मुक्तौ देहपातः कथञ्चन किन्तु कर्मक्षयादेव तथा सर्वत्र निश्चितः तेषु स्वलोकान् प्राप्तेषु धर्मजश्वात्मना सह ययौ पुरो देवरथस्तदास्यावततारः रथमारुहेति कथितो रथिना पुरतः शुनः आरोहमब्रवीन्नैतद्युक्तमित्याह सोऽपितम् नारुहेयं विना श्वानमिति तेन स्थिरोदिते स्वरूपं दर्शयामास धर्मो ह्याप्तश्वरूपताम् आनृशंस्य परत्वेन कीर्तिमेवात्मनो वृषः ख्यापयामास कौन्तेयरूपिणो धर्मसूक्तिभिः ततः स रथमारुह्य लोकानामुत्तरोत्तरम् अतिक्रम्याखिलान् राज्ञो जगाम श्रीपतिप्रियः सर्वेषामुत्तरं लोकमैन्द्रं प्राप्येदमेव ते स्थानमित्युदितो देवैर्दुर्योधनमवैक्षत सभ्रातृकञ्ज्वलन्तं च सर्वेषामुपरि स्थितम् तं दृष्ट्वा परमक्रुद्धो निमील्य नयने शुभे भ्रातरो मे क्व कृष्णा च कर्णाद्याः क्व च बान्धवाः धृष्टद्युम्नादयः पुत्रा हैडिम्बाद्याश्च सर्वशः यादवाश्चेति पप्रच्छ देवांस्ते च तमब्रुवन् किन्ते तैः स्वकृतं कर्म भुज्यतेऽत्र न चापरैः इत्युक्त आह पापोऽयं पृथिवीक्षयकारकः सर्वातिशङ्की मित्रधृन्नारायणपराङ्मुखः नास्तिकोऽतिशठः क्रूरो द्वेष्टा विष्णोश्च तद्भुवाम् कथं दुर्योधनस्थानं सर्वोत्तममवाप्तवान् कथञ्च सर्वधर्मज्ञा नारायणपरायणाः संस्थिताः परमे धर्मे दृश्यन्तेऽत्र न मत्प्रियाः यत्र सन्तस्तु ते सन्ति तत्र स्थातव्यमेव मे निरयेऽपि न चात्रापि ह्यनेन सह पापिना अस्य वीरतमस्येदन्धार्तराष्ट्रस्य युज्यते इत्युक्ता देवतादूतं स्वानां सन्दर्शनार्थिनः राज्ञः सम्प्रेषयामासुस्तत्सन्दर्शितवर्त्मना दुर्गन्धेन सुकृच्छ्रेण तमसा प्रावृतेन च गत्वैव कियतीं भूमिं तद्दुर्गन्धासहो नृपः इच्छन्निवर्तनं तत्र स्वानां वाच इवाशृणोत् क्षणं तिष्ठ महाराजसन्निधानबलात्तव वेदनानो न महतीत्येतच्छ्रुत्वा युधिष्ठिरः केयूयमिति पप्रच्छ दीनध्वनिविशङ्कितः भीमोऽहमर्जुनः कर्ण इत्याद्युक्तमिवाशृणोत् श्रुत्वा तत्कृपयाविष्टः शोकामर्षसमन्वितः आहदूत यथेष्टं त्वं गच्छ नाहमितो व्रजे न च स्वर्गेण मे कार्यं त्यक्त्वा स्वजनमीदृशम् इत्युक्तः प्रययौ दूतस्तस्थावत्र युधिष्ठिरः ततोऽत्र देवाः पुरुहूतपूर्वकाः समाययुस्नेहवशाद्युधिष्ठिरे तेष्वागतेष्वेव न तत्र वाचो दीना न दुर्गन्धतमोऽप्यपश्यत् स्वर्गोत्तमं देशमपश्यदेतदभ्रान्तचेताः स युधिष्ठिरस्तदा आहात्र धर्मः पुनरात्मसद्यशः प्रकाशयन् पाण्डुसुताभिधं स्वम् धर्माद्विशिष्टा हि सदा नृशंसता दृष्टा च सा त्वय्यधिका त्रिशो मया शक्रोऽप्युवाचैनमिदं मृषा ते प्रदर्शितं द्रोणकृते मृषा गिरः
कृच्छ्रादिदन्ते कथितन्न चातिविस्रम्भ आसीत् तव कृष्णवाक्ये न ह्याज्ञया वासुदेवस्य किञ्चित् पापं भवेत् सर्वविधर्मिणोऽपि ब्रह्मा परोक्ष्येऽपि विकर्मसूचकं प्रारब्धपापस्य विशासनं यथा पश्यात्र भीमप्रमुखान् सुखस्थान् सम्पूज्यमानां स्त्रिदशैः सुरूपान् कुतः परब्रह्मदृशां सुशुद्धसत्कर्मणां विष्णुपरायणानां परेण योगेन विसृष्टतन्वान् दुःखं भवेद्देववराधिपानाम् एते हि देवप्रवराः पृथिव्यां जाता भुवो भारजिहीर्षुमीशं प्रतोष्य तद्भावितबुद्धिकर्मभिः पुनश्च तेनैव सहापिरे दिवम् न ते नृपाद्यापि हि मानुषो गतो भावस्ततो द्वेष्टि सुयोधनादीन् निमज्य तद्विष्णुपदोदकेऽत्र विसृज्य देहं भज देवभावम् सुयोधनाद्या यदि मे सुपापा आरब्धपुण्यक्षयमाप्यनित्ये निःशेषसौख्योज्झितनित्यदुःखे वशाः पतिष्यन्त्य पुनर्निवृत्ताः देवांशजा ये तु समस्तशस्ते स्वमूलरूपं समवाप्य काले स्वतारतम्यानुसृतां विमुक्तिं प्राप्स्यन्ति नात्रापि विचार्यमस्ति इत्युक्ताश्वेव निमज्य गङ्गान् धर्मात्मजस्तत्र विसृज्य देहम् सद्यो बभौ दैवमवाप्य कायं विसृष्टरोषादिसमस्तदोषः स तु प्रपश्यन् स्वजनं समस्तं स्वमूलरूपातिसमीपसंस्थम् ददर्श भीमं च मरुत्समीपे मध्ये ज्वलन्तं मरुताङ्गणस्य स्प्रष्टुं च संस्कारवशादियेष निषिध्यतं प्राहसुराधिराजः येषा हि साक्षाज्जगतां प्रियस्य प्राणात्मनो जीववरेश्वरस्य प्राणप्रिया श्रीरिति नाम यस्याश्यमात्मकेऽस्मिन् रमते सदैका युष्मच्चतुर्देहगतस्य वायोर्वायुप्रिया भीमतनोस्तथैव भोगाय सृष्टा पुरुषोत्तमेन युष्मत्प्रियार्थं भवतां च दारैः प्रीतिस्ततो ह्यभ्यधिका बभूव भीमस्य चास्यास्तदनुस्म पार्थे ततो भवत्स्वेव यथाक्रमेण गुणानुसारेण समीरणस्य इयं हि सा शुद्धतनुः प्रजाता शच्यादियोगापगताग्र्यदेहा यूयं च सर्वे मरुतो विशेषसंयोगहीनाः स्वशरीरसंस्थाः स्पर्शेऽपि नास्याः पवमानपत्न्याः सुपूततालं भवतामिदानीं न चोत्तरत्रापि भवेत् कथञ्चिद्दिवौकसां मानुषदेहिनो यथा इतीरितन्तं प्रतिसन्निवृत्तं विनाशयन्मानुषवासनां स्वयम् समाश्लिषच्छुद्धतनुस्तनोत्थो धर्मो हरेः सो भवदाशु तत्समः ततस्तु पार्था अखिलाः स्वमूलरूपैः सहैवा विविशुर्मुदान्विताः स्वीयानि सद्मानि ततोऽप्यनूनभोगाः सदारान्यवसंश्च तत्रापि कृष्णेन समागमो भूत्पुरेव तेषामपि तत्पराणाम् चिक्रीड एभिः सहितस्तथैव कृष्णोऽपि तद्वत्सरथोऽर्जुनेन कर्मक्षयादेव सुरेतरास्तु पुण्यक्षयं प्राप्य भुवि प्रजाताः 430 ते संवत्सराणामनुभूय दिव्यान् भोगान् नरत्वेऽपि सदेश्वरोऽहमसज्जगच्चेति धियाप्नुवंस्तमः दुःखेऽपि तेषामिह तारतम्यं कलेः परं दुःखमिहाखिलाच्च यथा विरिञ्चस्य सुखं परं स्यान्मुक्तौ हरिद्वेषकृतो विशेषः केचित् पिशाचासुरराक्षसत्वमवाप्य विष्णोरपि तत्पराणाम् द्वेषात्तमोऽन्धं त्वरया समाप्नुयुर्देवाः स्वकाले निजयोग्यमुक्तिम् तदैव कृष्णापि भुवि प्रजाता प्रीत्यै हरेरन्धतमस्य पातयत् महासुरान् विष्णुपरार्जुनाद्याकृते प्रजाता हरितोषणाय पुनश्च ते स्थानमवाप्य सर्वे स्वीयं परान्ते तु विमुक्तिमाप्नुयुः वायुत्वमाप्तः स हनूमदंशो ब्रह्मं पदं प्राप्य वृकोदरश्च
वागीश्वरी त्वं गतयैव कृष्णया सहैव मुक्तिं गमिताखिलोत्तमाम् भुविद्युलोके च विरिञ्चतायां मुक्तौ च ताभ्यामधिकं समस्तात् सन्तोष्यते पूर्णगुणो रमेशः सदैव नित्योर्जिततद्रतिभ्याम् भूषन्न योधि बभ्रूषु नन्नते बलित्था तद्वपुषे धायिदर्शतम् तां सुते कीर्तिं मघवन्महित्वा इत्यादि सूक्तानि च तत्प्रमाणम् अन्यानि वाक्यानि च वैदिकानि सपञ्चरात्रोक्तिपुराणकानि पृष्टश्च भीष्मोऽत्र युधिष्ठिरेण तन्मोक्षधर्मेष्वपि किञ्चिदाह एवं प्रयातेषु सकेशवेषु स्वानेव लोकान् यदुपाण्डवेषु परीक्षिताद्यास्तु तदन्वयोत्था व्यासानुशिष्टाः पृथिवीमरक्षन् तैक्षेमकान्तैरिह भारतादिशास्त्राणि शृण्वद्भिरशेषविद्भिः व्यासप्रसादाच्च कलौ च धर्मो ज्ञानञ्च सूत्रातमगान्ननाशम् संवत्सराणां तु सहस्रके गते प्राप्तेषु विद्यामखिलेषु सत्सु दग्धाः पुरा ये त्रिपुरं घतैव रुद्रेण जाताः पृथिवीतले ते अदर्शनं सर्वमुनीन्द्रवृन्दैः सहैव सज्ञानमहानिधाने व्यासे प्रयातेऽपि सुतत्त्वविद्या तत्सम्प्रदायादपि तैरवाप्ता उत्सादितत्वात्तु दुरागमानां तत्सम्प्रदायश्च च नाशितत्वात् प्रसारितत्वाच्च सदागमानां पापा अपि ज्ञानमवापुरेतत् शुनापुरोडाशमिवावलीढं वेदश्रुतिं वान्त्यजनैरवाप्ताम् अनन्तदुःखाप्तिसु योग्यदैत्यैर्विद्यामवाप्तान् तु न सेहिरे सुराः नावाग्गतिः क्वापि सुवेदिनां भवेत् प्राप्यं सुखं नित्यमवश्यमेभिः प्राप्यन्तमोऽन्धं त्वसुरैर्न मुक्तिः कदाचिदप्येतदचिन्तयन् सुराः ज्ञानप्रदानाय सतां तदन्यज्ञानप्रणाशाय च विष्णुनैते कृप्तास्ततस्ते स विरिञ्च शर्वा विज्ञापयामासुरुपेत्य विष्णुम् क्षीरोदधेरुत्तरतीरनिष्ठितैरभिष्टुतः सुष्टुतिभिः पुरुष्टुतः प्रदायतेषामभयं रमापतिः क्षणादभूच्चारुतमाकृतिः शिशुः यस्त्रैपुराणां प्रथमोऽत्र जातः शुद्धोदनेत्येव जिनेति चोक्तः क्षेत्रे गयाख्येश्च शिशुं प्रजातं सम्प्रास्य दूरेऽत्र बभूव विष्णुः अजानमानास्वशिशुं गतन्तं शिशुं हरिं वीक्ष्य निजं स्म मेनिरे तेषां तदा वैदिककर्म वीक्ष्य सम्प्राहसत्तद्वपुषैव केशवः तञ्जातमात्रं प्रहसन्तमीक्ष्य सुविस्मितैः पृष्ट उवाच विष्णुः बुद्धोऽहमित्येव सुनित्यबोधाज्जगाद चैषामथ बुद्धदर्शनम् तथाप्यविश्वासमेव क्ष्यतेषां सस्मारदेवानखिलान् जनार्दनः विज्ञायते तस्य मनोगतं निजान् प्रचिक्षिपुर्हेति गणानमुष्मिन् सजातमात्रः शिवपूर्वकाणां शूलादिहेतिरखिलानि गीर्य दैत्यातिमोहाय निजं च चक्रं स्वमुक्तमाश्वेव वशी समग्रहीत् तदासनत्वेन विधाय तस्मिन् समास्थितं देवगणाः प्रणम्य जग्मुस्वधामानि वचांसि चास्य स्वीचक्रुराश्वेव जिनादिदैत्याः ते ज्ञानधर्मावपहाय पापा विमोहिता देववरेण सर्वे जग्मुस्तमोऽन्धं क्षणिकं समस्तं ज्ञानं न सच्चेति दृढं स्मरन्तः नारायणोऽप्याप्य सुरेन्द्रवृन्दं वृत्तं च तेषामखिलं निगद्य पृष्टश्च तैराह निजं हृदि स्थं बौद्धागमार्थं श्रुतिबन्धमोचनम् क्षणादयः क्षणिकास्तद्विशेषा यतः प्रयान्त्येव निसर्गतोऽखिलाः ततस्थिरत्वेऽपि विशेषसंशयादुक्तं क्षणस्थायि मया समस्तम् तद्वान् विशेषश्च यतो न भिन्नौ सदा स्वनिर्वाहकशक्तियुक्तौ अतः क्षणस्थायि समस्तमेतत्स्थिरात्मकं चेति हि नास्ति भेदः ज्ञोऽहं सदैकः परमो मयैतत्सदाननीयं हि यतो स्वतन्त्रम्
ज्ञानात्मकं विश्वमतोमयोक्तं जडस्वरूपं च किमुस्म चेतनम् शंशीलकोऽहं यत एव चोच्चश्रूनामकस्तद्धिमया निधेयम् शून्याभिधं दोषविरुद्धरूपो दोषोज्झितोऽन्यस्त्वखिलादनामा येनैव साध्यं त्वसदेव नामतस्त्वभाव येनैव भवेद्यतस्तत् इत्यादिबोद्धव्यमिदं समस्तं मयोदितं क्वापि न हेयमस्ति इत्यादिदेवान् प्रतिबोधयंश्च देवैः सहोवास स बुद्धदेवः गत्वा स्वधामाप्यपरेण रूपेणास्ते पृथक् चैकतनुर्यथेष्टम् ततस्तु बुद्धोदितपक्षसंस्थो जिनोऽपि चक्रे मतमन्यदेव बौद्धेन जैनेन मतेन चैव दैत्यांशकाः प्रीतिमगुः समस्ताः प्रशान्तविद्येत्यभिधं तथान्यद्बुद्धोक्तशास्त्रं त्रिदशा अवाप्य तोषं ययुर्वेदसमस्तसारं यामास्थितानामचिरेण मुक्तिः अन्ये मनुष्या अपि भारताद्यं सत्सम्प्रदायं परिगृह्य विष्णुं यजन्त आपुः परमाङ्गतिं तन्न सेहिरे क्रोधवशादिदैत्याः शैवन्तपस्ते विपुलं विधाय जगद्विमोहोर्जितशक्तिमस्मात् प्राप्य प्रजाता भुवि मोहनं च चक्रुः कुतर्कैरभिधां वदन्तः दुर्गा पुनर्विप्रकुलेऽवतीर्णा हनिष्यति व्रातमथासुराणाम् ततः कलेरन्तमवाप्य धर्मज्ञानादिकल्याणगुणप्रहीने लोके विरिञ्चत्रिपुरघ्नशक्रपूर्वाः पयोब्धिं त्रिदशाः प्रजग्मुः नारायणस्तैस्तुतिपूर्वमर्थितो भवाय लोकस्य सशंफलाख्ये ग्रामे मुनेर्विष्णुयशोभिधस्य गृहे बभूवा विरचिन्त्य शक्तिः कलेस्तु कात्कारत एष कल्की ज्ञानं कलङ्कं सुखमेव तद्वान् कल्कीति वा तेन समस्तदस्युविनाशनं तेन दिनाद्व्यधायि अधर्मवृत्तं विमुखं हरेश्च निहत्य निःशेषजनं तुरङ्गी संस्थापयामास धर्मकेतुज्ञानं स्वभक्तिं च निजप्रजासु इत्याद्यनन्तानि हरेरुदारकर्माणि रूपाणि च सद्गुणाश्च नित्यव्यपेताखिलदोषकस्य ब्रह्मेत्यनन्तेति च नामयेन आनन्दतीर्थाख्यमुनिः सुपूर्णप्रज्ञाभिधो ग्रन्थमिमं चकार नारायणेनाभिहितो बदर्यान्तस्यैव शिष्यो जगदेकभर्तुः यस्तत्प्रसादादखिलांश्च वेदान् स पञ्चरात्रान् सरहस्यसङ्ग्रहान् वेदेतिहासांश्च पुराणयुक्तान् यथा वदन्या अपि सर्वविद्याः समस्तशास्त्रार्थविनिर्णयोऽयं विशेषतो भारतवर्त्मचारी ग्रन्थः कृतोऽयं जगताञ्जनित्रं हरिं गुरुं प्रीणयता मुनैव विनिर्णयो नास्त्यमुना विना यद्विप्रस्थितानामिह सर्ववाचाम् तद्ब्रह्मसूत्राणि चकार कृष्णो व्याख्यातथैषामयथा कृतान्यैः निगूहितं यत्पुरुषोत्तमत्वं सूत्रोक्तमप्यत्र महासुरेन्द्रैः जीवेश्वरैक्यं प्रवदद्भिरुग्रैर्व्याख्याय सूत्राणि चकार चाभिः व्यासाज्ञया भाष्यवरं विधाय पृथक् पृथक् चोपनिषत्सु भाष्यम् कृत्वाखिलान्यं पुरुषोत्तमं च हरिं वदन्तीति समर्थयित्वा तनुस्तृतीयापवनस्य सेयं सद्भारतार्थप्रतिपादनाय ग्रन्थं चकारे मुदीर्णविद्या यस्मिन् रमन्ते हरिपादभक्ताः यदीमनुप्रदिवो मध्व आधवे गुहासन्तं मातरिष्वामथायति इत्यादिवाक्योक्तमिदं समस्तं तथा पुराणेषु च पञ्चरात्रे अत्रोदितायाश्च कथाः समस्ता वेदेतिहासादिविनिर्णयोक्ताः तस्मादयं ग्रन्थवरोऽखिलानां धर्मादिमोक्षान्तपुमर्थहेतुः किञ्चोदितैरस्य गुणैस्ततोऽन्यैर्नारायणः प्रीतिमुपैत्यतोलम् यस्य त्रीण्युदितानि वेदवचने रूपाणि दिव्यान्यलं बट्तद्दर्शनमित्थमेव निहितं देवस्य भर्गो महत्
वायो रामवचोऽनयं प्रथमकं पृक्षो द्वितीयं वपुर्मध्वो यत्तु तृतीयमेतदमुना ग्रन्थः कृतः केशवे यः सर्वगुणसम्पूर्णः सर्वदोषविवर्जितः प्रीयतां प्रीत एवालं विष्णुर्मे परमः सुहृत् इति श्रीमदानन्दतीर्थभगवत्पादाचार्यविरचिते श्रीमन्महाभारततात्पर्यनिर्णये पाण्डवस्वर्गारोहणं नाम 32 श्रीमध्वेषार्पणमस्तु।